गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। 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 गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां श्री
श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां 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 श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां
विषजीपवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजीपवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजीपवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजीपवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजीपवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजीपवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजीपवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजीपवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजीपवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजीपवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजीपवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजीपवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजीपवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजीपवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजीपवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजीपवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजीपवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजीपवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजीपवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजीपवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजीपवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः।
सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये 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 सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे सर्व
सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। गुरवे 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 सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये
श्रीदक्षिणामूर्तये नमः। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां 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 श्रीदक्षिणामूर्तये